ओम व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्य विचारः प्रचलति। अद्य तादौ च नीतिकृत्यतौ इति सूत्रविषये अनिगन्तोञ्चतौ वप्रत्यये इति सूत्रविषये च विचारः जायमानो वर्तते। तादौ च नीतिकृत्यतौ इति सूत्रस्य विचारः कीदृशः इति पूर्वं ज्ञायते काशिकाकारदृष्ट्या। काशिकाकारः कथयति तकारादौ च तु वर्जिते नीतिकृति परतः गतिरनन्तरः प्रकृतिस्वरः भवति। अर्थात तकारादि प्रत्ययः परे भवति किंतु तु शब्द वर्जिते नीति कृति परतः अर्थात यत्र तु शब्दः प्रत्ययत्वेन स्थितः न स्यात् तो तु शब्द वर्जिते नीति कृति अर्थात नकारित संज्ञकः कृत प्रत्ययः परे भवतु तदा गतिरनन्तरः प्रकृतिस्वरः भवति यथा प्रकर्ता इत्यत्र वर्तते। प्रपूर्वक क्री धातुः प्रकर्तुम् अत्र तुमुन् प्रत्ययः वर्तते। तो प्रकर्ता क्षमतां प्रकर्ता इति पूर्वं वर्तते त्रिच प्रत्ययः। तो त्रिच प्रत्ययः अयं वर्तते। अत्र तकारादि प्रत्ययः त्रिच भवति। तु वर्जितश्चापि तु वर्जितः नित प्रत्ययः तुमुन् इति वर्तते। केवलं तु मात्रं नास्ति, तुमुन् इति तस्य स्वरूपं वर्तते। तुम् अन्यति अर्थ वर्तते। एवं प्रकृतिः इत्यत्र प्रपूर्वक क्री धातुः तिन् प्रत्ययः अत्र नित प्रत्ययः वर्तते तु नास्ति। एवं एतेषु स्थलेषु क्षमतां प्रकर्ता इत्यत्र त्रिण् प्रत्ययः वर्तते। त्रिण् तो त्रिण् प्रत्ययः नित भवति। यतोहि यः तकारादि प्रत्ययः स्यात् सः नित भवेत् किन्तु तु तुन् इति प्रत्ययः न स्यात्। तु इत्युक्ते तुन् इति प्रत्ययः भवति, स न भवेत्। तेन प्रकर्ता इत्यत्र त्रिण् प्रत्ययः प्रकर्तुम् इत्यत्र तुमुन् प्रत्ययः प्रकृतिः इत्यत्र तत्र तीन प्रत्ययः एवं स्वरूपम् एतस्य वर्तते। तस्मिन् परे अत्र पूर्वपदि प्रकृतिस्वरः भवति प्रकर्तुं गतिरनन्तरः। गतिः अत्र प्र सर्वत्र वर्तते, तस्य अनन्तरः क्री धातु घटकः यः ककाराकारः सः उदात्तः भवति। अन्ये सर्वे तत्र अनुदात्तः भवन्ति। कृतस्वरबाधनार्थं वचनं वर्तते। अत्र कृतस्वरव्याधनार्थं अर्थात गतिकारको पदात् इति सूत्रेण प्राप्तः यः कृतस्वरः तस्य बाधनार्थम् अत्र वर्तते। तादाविधि किम् अर्थात तादि अत्र प्रत्ययः स्यात्। तो अत्र प्रजल्पाकः अत्र तादि प्रत्ययः नास्ति। अत्र एवं नीति इति किं प्रकर्ता अत्र त्रिच प्रत्ययः वर्तते। अतः अत्रापि न भवति। कृतग्रहणम् उपदेशे ताद्यर्थं कृतग्रहणम् उपदेशे तकारादि स्यात्। तेन इहापि यथा स्यात् प्रलपिता प्रपूर्वकलप धातुः अत्र त्रिण् प्रत्ययः अत्राभिवृद्धिः। यद्यपि अत्र
इकाराः तत्र तादिः नास्ति, यतोहि इडागमः भवति। इडागमत्वात् तस्य तादित्वं बाधते, किन्तु उपदेशे सः तत्र तृण इति रूपेण वर्तते। एवं प्रलपितुम् इत्यत्र तृण तुमनुरूपम् एतस्य स्वरूपं वर्तते, तकारादित्वम् अतः भवति। अताविति किम्, अर्थात् तु इति न भवति, तर्हि आगन्तुः इति। आगन्तुः इत्यत्र तुन् प्रत्ययः वर्तते, अतः अत्र न भवति। एवं रूपेण एतस्य विचारः अत्र कृतः वर्तते तस्मिन् सूत्रे। पश्यामः वयं भाष्यग्रन्थं, भाष्यकारः एतद्विषये किं विचारयति। भाष्यकारः कथयति तादौ च निति कृत्यतौ इति सूत्रे कृत् ग्रहणं यद् वर्तते तस्य प्रयोजनं किमस्ति, कृत् ग्रहणं किमर्थम् इति भाष्यपङ्क्तिः। भाष्यकारः कथयति यथा तकारादिग्रहणं कृत् विशेषणं विज्ञायेत तकारादौ निति कृति, अर्थात् तकारादिग्रहणं कृत् विशेषणं विज्ञायेत। तकारादि यत्र तादौ इति लिखितं तदादौ तादौ निति कृति, एवं एतस्वरूपं वर्तते। तादौ निति कृति परे, तादौ तादौ निति कृति, तादौ नाम तकारादौ, तो तकारादौ नीति कृति परे पूर्वपद प्रकृति स्वरा भवति, न तु अतौ न तु तौ, अर्थात् तु परे न भवति। अत्र पुनः भवति अथ अक्रियमाणे कृतग्रहणे तकारादिग्रहणं कस्य विशेषणं स्यात्। यदा कृति नोच्यते तर्हि यत् तकारादिग्रहणं वर्तते तादौ इति यद् विशेषणं वर्तते तत् कस्य विशेषणं स्यात्, कृत्यभावे। तदा उच्यते उत्तरपद विशेषणं, यत्किम् उत्तरपदं तस्य विशेषणं स्यात्। यत् उत्तरपदस्य उत्तरपदे एव भवति परे, यथा गतिरनन्तरा इति सूत्रस्य अत्रापि अनुवृत्तिर्जायते। उच्यते तत्र को दोषः तथैव भवितुमर्हति। तदा इहैव स्यात् प्रतरिता प्रतरितुम्, इह न स्यात् प्रकर्ता प्रकर्तुम् इति। कथमत्र स्यात् तत्र न भवेत्, इहैव स्यात् प्रतरिता प्रतरितुम् इति। प्रपूर्वक त्रिधातु तस्मात् तृण प्रत्ययः, प्रपूर्वक त्रिधातु तस्मात् तुमुनु प्रत्ययः। अयं त्रिधातुः सेट् वर्तते, अतः इडागमः अत्र भवति। प्रतरिता प्रतरितुम् इति जायते। अत्र तादि उत्तरपरत्वम् अत्र जायते, नित्यनित्वमपि वर्तते, अतः अत्र भवितुमर्हेत्। प्रकर्ता प्रकर्तुम् इत्यत्र न स्यात्। कथं न स्यात् इति विषये वयं विचारयामः। यतोहि अत्र किमस्ति, गतेश्वर विधानात् क्रियायोगे गतिसंज्ञा विधानात् तकारादिः कृतयेव संभवति न अन्यः इति मत्वा तत्कृतग्रहणं किमर्थम् इति प्रश्नः अत्र जायते। तो एवं अत्र दोषः कः, प्रतरिता प्रतरितुम् इत्यत्र तु स्यात्, प्रकर्ता प्रकर्तुम् इत्यत्र न स्यात्। यद्यपि तादि उत्तरपदत्वम् अत्र वापि वर्तते, तर्हि कथं न भवति इति प्रश्नः अत्र जायते। अत्र तादे इति विषये अत्र चिन्त्यते। यतोहि यथा तकारादिग्रहणं कृत विशेषणं विज्ञाय तकारादो निति कृति इति एवं रूपेण यत् चिन्तितं तद्विषये अत्र कैयटः कथयति। निति इत्यनेन प्रत्ययग्रहण परिभाषया तदन्तस्य उपस्थानात् तस्यैव तकारादित्वं विशेषणं स्यात्। तेन नान्तं यत् उत्तरपदं तादृशं भवति प्रतरिता इति प्रतरितुम् इति।
तत्र तु भवितुमर्हेत्। तकारादित्वं नित्यं च तत्र वर्तते। यतो हि उत्तरपदे स्यात् तत्र तदादिविधिः तु भवत्येव तदादित्वं विशेषणं स्यात्। निति इत्यनेन प्रत्ययग्रहण परिभाषात् तदन्तस्य उपस्थानात् नकारान्तस्य तादित्वस्य, नकार तादित्यस्य रूपेण तस्य ग्रहणं स्यात्। कृद्ग्रहणे तु श्रुतस्य तादित्वं विज्ञायते। यत्र कृद्ग्रहणे तु श्रुतस्यैव विज्ञायते, अन्यस्य न विज्ञायते। एवं अत्र तादृशी स्थितिः अत्र वर्तते। एवं एतद्विषये अत्र अग्रे भाष्यकारः कथयति तादौ निति कृद्ग्रहणानर्थक्यं, तादौ निति कृद्ग्रहणम् अनर्थकं, क्रियमाणेऽपि वै कृद्ग्रहणे अनिष्टं शक्यं विज्ञातुम्। अनिष्टं शक्यं विज्ञातुम् अर्थात् तकारादौ उत्तरपदे निति कृति इति स्वरूपं स्यात् तस्य। एवं अत्र उच्यते, अर्थात तकारादौ उत्तरपदे निति कृति परे एवं स्यात्। अक्रियमाणे च इष्टम्, अत्र तत्र नित यः तकारादिः तदन्ते उत्तरपदे, यदा न क्रियते तो नित यः तकारादिः तदन्ते उत्तरपदे। तो एवं रूपेण अत्र प्रकर्ता प्रतरिता प्रतरितुम् इत्यत्र भवितुमर्हेत्। तदा उच्यते यावता क्रियमाणे च अनिष्टं विज्ञाते अक्रियमाणे च इष्टं, क्रियमाणे च अनिष्टं विज्ञाते। अर्थात् कृतग्रहणं यदा क्रियते तदा अनिष्टं भवति, अक्रियमाणे च इष्टं सिद्ध्यति। तर्हि अक्रियमाणे एव इष्टं विज्ञास्यामः, अक्रियमाणे एव इष्टं तत्र स्यात्। तदा एतद्विषये उच्यते, किन्तु अत्र एकं एतद्विषये किञ्चित् विचारणीयमस्ति। अत्र तादौ निति कृद्ग्रहणम् अनर्थकम् एतत् सम्पादनस्य यः विचार अत्र भाष्यकारस्य जातः तत् तत्र कः अभिप्रायः, यम् अभिप्रायम् आदाय अयं विचारः भाष्यकारस्य संजातः। तत्र कारणम् एवं वर्तते, उतश्च प्रत्ययाद संयोग पूर्वात् इति एकं सूत्रं वर्तते। तत्र उक्तमस्ति विशेषण विशेष्य भावे अत्र किं भवति, स्वेच्छा भवति कामचारात्। असंयोग पूर्व ग्रहणेन अत्र उकारः विशेष्यते न तु प्रत्ययः। एवमेव अत्रापि तादिग्रहणेन निधि विशेषते न तु तदन्तं विशेषते। अनया रीत्या तादृशः अत्र व्यवहारः दर्शितः भवति भाष्यकारस्य। तद्रीत्या अयं प्रश्नः जायते यत् क्रियमाणेऽपि वै कृद्ग्रहणे अनिष्टं शक्यं विज्ञातुं तकारादौ उत्तरपदे निति कृति एवं रूपेण तस्य स्वरूपं स्यात्। अक्रियमाणे च इष्टं विज्ञास्यामः इति भाष्यकारः अत्र सम्पादयति। अयं पूर्वपक्षः। सिद्धांत पक्षः का तद्विषये भाष्यकारः कथयति कृदुपदेशे वा ताद्यर्थम इडर्थम, कृदुपदेशे तर्हि ताद्यर्थम इडर्थम कृद्ग्रहणं कर्तव्यम्। कृदुपदेशे यः तकारादि कृत उपदेशे वर्तते तस्य यथा ग्रहणं स्यात् तथा तस्य बोधः स्यात्। एतदर्थम् अत्र कृद्ग्रहणम् आवश्यकम्। उपदेशे तादौ कृति न तु तत्र प्रयोगे तादित्वं तस्य विवक्षितमस्ति, अपि तु उपदेशे विवक्षितमस्ति। अत्र प्रयोजनं किमस्ति, उपदेशे तादित्वं विवक्षितम्। उच्यते ईडर्थम, यतो यदा इडागमः भवति यदागमः तद्गुणीभूता तद्ग्रहणे गृह्यन्ते इति कृत्वा इकारादित्वं त्रिण् प्रत्ययस्य तमोनु प्रत्ययस्य तत्र स्यात्। तेन तत्र तादित्वं तस्य तत्र भङ्गः स्यात्। एवमेव अर्थम् अत्र तथा उच्यते। तेन इडादौ अपि सिद्धं भवति प्रलपिता प्रलपितुम्। अतः अत्र उपदेशे एव तत्र
कृतिग्रहणस्य आवश्यकत्वात् तेन प्रलपिता इत्यत्र कार्यसिद्ध्यर्थं स्वरसिद्ध्यर्थम् अत्र कृतग्रहणं कृतं वर्तते। एवं रूपेण भूयान् विचारः एतस्मिन् सूत्रे भगवता भाष्यकारेण विहितः। अधुना वयं पश्यामः अपरं सूत्रम् अनिगन्तोञ्चतौ व प्रत्यये। एतस्य सूत्रस्य किं तात्पर्यम्? अत्र काशिकाकारः वदति यत् अनिगन्तः गतिः, यः गतिः इगन्तः न भवेत्, अतः परि प्रति एवं रूपाः ये गतिसंज्ञकाः प्रादयः ते इगन्तः भवन्ति, यन्तः भवन्ति। अत्र कथं भूतः गतिः अत्र स्यात्? अनिगन्तः गतिः, यः इकारान्तः न स्यात्। तो तादृशः अनिगन्तः गतिः प्रकृतिस्वरः भवति अंचतौ व प्रत्यये परतः। प्रकृतिस्वरः अर्थात् प्रकृतिस्वरं प्राप्नोति। कदा प्राप्नोति? अंचतौ व प्रत्यये परतः। व प्रत्यय अर्थात् अत्र क्विप् प्रत्यये, क्विप् प्रत्यये विच् प्रत्यये, यतो क्विप् प्रत्यय इत्यत्र वकारः अवशिष्यते, एवं विच् प्रत्यये केवलं वकारः अवशिष्यते, अतः व प्रत्यय इत्युक्तम् अत्र वर्तते। तो अत्र व प्रत्यये परतः किं भवति? अनिगन्तः गतिः प्रकृतिस्वरं लभते। यथा प्राङ्, अत्र प्राञ्चति इति प्राक्, प्राङ् इत्यपि भवति। क्विन् प्रत्ययः यदा आदिः अत्र क्विन् प्रत्ययः स्यात्, क्विन् प्रत्ययः अत्र प्राङ् इति भवति। तो प्राङ् प्राञ्चौ प्राञ्चः इति जायते। अत्र सर्वत्र प्र इति अत्र वर्तते गतिसंज्ञकः। अत्र उत्तरपदत्वेन व प्रत्ययान्तः अञ्च अत्र भवति अङ् इति, सः अत्र तस्मिन् परे पूर्वपदप्रत्ययस्वरः अत्र लभते गतिः। एवं प्राञ्चौ इत्यत्र प्राञ्च तथैव स्वरिते वानुदात्ते पदादौ इति अयम् एकादेशः उदात्तः एकदा भवति एकदा स्वरितः भवति, यतो यत्र दीर्घः भवति। पराङ् पराञ्चौ पराञ्चः अत्रापि तथैव बोध्यम्। अत्र परा इति शब्दः वर्तते, प्रपरा प्रपरा परा इति अर्थः। तो पराङ् पराञ्चौ पराञ्चः इत्यापि तथैव बोध्यम्। अनिगन्तः इति किं? प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः अत्र तथा नास्ति, यतो हि प्रति इति इगन्तः अत्र वर्तते, अतः अत्र न भवति। तो प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः कृदुत्तरपद प्रकृतिस्वरः इह भवति अत्र गतिरनन्तरः इति सूत्रेण। अत्र कृदुत्तरपद प्रकृतिस्वरः भवति। व प्रत्यय इति किम्? उदञ्चनः। उदञ्चनः अत्र किमस्ति? अत्र उदञ्चनः इत्यत्र स्वरूपं तस्य वर्तते। अत्र चोः अनिगन्तः अञ्चतौ अप्रत्यय इत्येश्वरो विप्रतिषेधेन पराजय, तत्तु अन्यत्। उदञ्चनः इत्यत्र अत्र व प्रत्ययः नास्ति, यत्र ल्युट् प्रत्ययः भवति। ल्युट् प्रत्ययः युत्यस्थान अन् इत्यस्य अत्र अञ्चनः इति भवति, उदञ्चनः अञ्चधातुः। अत्र व प्रत्ययस्य अभावात् अत्र न जायते अयं स्वरः, अतः अत्रापि तत्र गतिरनन्तरः इति सूत्रेण स्वरव्यवस्था जायते, कृदुत्तरपदस्वरत्वम्। अत्र परापूर्वक अंच धातु यदा अत्र क्युप् प्रत्ययः भवति, चोर गन्ते अंचतौ व प्रत्यय इत्ते स्वरः भवति विप्रतिषेधे। चोः अनिगन्तेञ्चतौ व प्रत्यय इति तत्स्वरूपं जायते। तत्रैव अयं स्वरः जायते विप्रतिषेधेन, अर्थात् विप्रत्वात् प्रभाति। तेन पराचः पराचा अत्र, अर्थात् चौ इति यत् पूर्वपदन्तो दात्वत्वं विधीयते तत्
चू शब्देन अत्र लक्ष्यते तेन चोह अत्र यः स्वरः भवति तस्यैव स्वरस्य विषये भवति तो चोह इति अनिगन्तं जितो वा प्रत्यय इत्येष स्वरः भवति विप्रतिषेधेन अर्थात् अत्र कार्यम एवं वर्तते अत्र पूर्वपद शब्दः पूर्वपदस्य उदः उदात्ते स्वरिते वा वर्तते एवं रूपेण तत्र तथा प्रतिपादितमस्ति तो फलतः अत्र किं भवति अर्थात् अत्र चू स्वरः दधीचः दधीचा इत्यत्र यत्र गतिर्नास्ति तत्र चरितार्थः एवं अनिगन्तस्वरः अर्थात् अनिगन्तो जतो व प्रत्यय इत्येष स्वरः अत्र पराङ् पराञ्चौ पराञ्चः इत्यत्र चरितार्थः पराचः इत्यत्र उभय प्रसंगे परत्वात् अत्र अनिगन्तस्वरः एव भवति तद्विषये अत्र उच्यते यत् चौ इत्यत्र उच्यते चौ इत्यत्र सेव एतदुर्भसंज्ञा निमित्ते प्रत्यय अलोपे कृते अत्र कथितं वर्तते चोह अनिगन्तस्व इत्येव स्वरः इष्यते अर्थात् चोह इति सूत्रेण अत्र अनिगन्ते अंचतो परे एव प्रत्यय परे इत्येष स्वरः इष्यते अर्थात् अन्यः स्वरः न भवति इत्यर्थः अर्थात् अत्र अनिगन्तः स्वरो भवति विप्रतिषेधे चो इति सूत्रं प्रबाद्य अत्र अनेन सूत्रेण प्रकृतिसूत्रेण अत्र स्वरः भवति विप्रतिषेधेन इति विप्रतिषेध शब्दस्य अत्र अध्याहार्यः करणीयः एवं रूपेण अत्र टीकाकारैः कथितम् अधुना वयं पश्यामः अपरम् एतत् सूत्रस्य भाष्यग्रन्थम् भाष्यकारः अत्र कथयति भाष्ये अत्र भूयान् विचारः वर्तते भाष्यकारः कथयति अनिगन्तेन च तौ वप्रत्यय इत्यत्र अनिगन्त प्रकृतिस्वरत्वे यणादेशे प्रकृतिस्वर भाव प्रसंगः अर्थात् अनिगन्त प्रकृतिस्वरत्वे अर्थात् अनेन सूत्रेण अनिगन्त प्रकृतिस्वरत्वे यणादेशे प्रकृतिस्वर भावः प्राप्नोति यणादेशे यत्र यण् भवति यथा प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्च यण् इति सति प्रतीचः इत्यादौ अर्थवद अनिगन्तग्रहणम् अतः अत्र तस्य न ग्रहणं भवति प्रत्यङ् इत्यादौ यणादेशे कृते अनिगन्तत्वात् प्रकृतिस्वरप्रसङ्गः अत्र प्राप्नोति यणि सति तस्य अनिगन्तत्वं जायते एव इति तात्पर्यमादाय अयं प्रश्नः सञ्जातः तद्विषये उच्यते अनिगन्तवचनम् इदानीं किमर्थं स्यात् यदा प्रत्यङ् प्रत्यञ्चौ इत्यत्र भवति यणादेशे सति तर्हि अनिगन्तग्रहणस्य किं तात्पर्यं भवति तस्तात्पर्यं तु एतदेव यत् इगन्ताः ये गतिसंज्ञकाः वर्तन्ते तेषां ग्रहणं न भवेत् किन्तु अत्र यणिसे तथा भवितुमर्हति तर्हि अनिगन्त वचनम् इदानीं किमर्थं स्यात् इति प्रश्नः तद्विषये उच्यते अनिगन्तवचनं किमर्थमिति चेत् अयणादिष्टार्थम् अयणादेशार्थम् एतस्य यत्र यणादेशः नास्ति तद्विषये एतस्य ग्रहणं भवति यदा यणादेशो कदा यणादेशो न यदा शाकलम् अर्थात् एतस्य किं तात्पर्यम् अर्थात् तत्र यणादेश कदा न यणादेशो भवति यदा शाकलम् तो अत्र शाकलम् इत्यस्य किं तात्पर्यं वर्तते तद्विषये अत्र अग्रे विचारः वर्तते तद्विषये तत्रैव वयं कथयामः अधुना यः भाष्यग्रन्थः वर्तते यादृशः तद्विषये एव तत्स्वरूपं तस्य अर्थं वा कथयामः तत्र अनिगन्तवचनं किमर्थम् इति चेत् अयणादिष्टार्थम् अयणादेशार्थम् एतस्यात् यत्र यणादेशानो तदर्थम् अत्र अनिगन्तवचनं वर्तते यदा यणादेशो न कदा यणादेशो न भवति यदा शाकलम् इत्यस्य किं तात्पर्यं तत्र अग्रे उच्यते अत्र यथा अत्र शाकलविषये यतोहि शाकलाचार्यस्य यानि कार्याणि सन्ति तद्विषये एतस्य स्वरूपं जायते अर्थात् कदा यणादेशो न भवति यदा शाकलम् अर्थात् शाकलाचार्यस्य यथा लोपः शाकल्यस्य इत्यादि विषये
एवं कथनं भवति तदा उच्यते। किमुक्तम् उक्तं वा किमुक्तं समासे शाकलं न भवति। अर्थात् समास विषये अत्र लोपः शाकल्यस्य इत्यादि सूत्रस्य प्रवृत्ति अत्र न जायते, तद् विषये अत्र भवितुम् अर्हति। समास शाकलं न भवति, तो समास विषये तस्य प्रवृत्तिर्न जायते। अनिगन्तः इत्यदेपेक्षया विकल्पः यत्र तर्हि अंचेतर अकारः लुप्यते, प्रतीचः प्रतीचा, तत्र किं स्यात्? तदा उच्यते तत्र चु स्वरः तत्र बाधकः भविष्यति, तथा चु इति सूत्रेण तत्र स्वर व्यवस्था स्यात्। अत्र अयमेव इष्यते, चु स्वरः तत्र बाधकः भविष्यति, अयमेव इष्यते। वक्ष्यति हेतत् चोः अनिगन्ते च व प्रत्यय इति। अर्थात यत्र अनिगन्तः वर्तते शब्दः, अनिगन्तः अंचतौ व प्रत्यय परे, तत्र अनेन स्वर व्यवस्था जायते। तेन यत्तर्हि न्यध्यो प्रकृति स्वरम शास्त्री तद्विषये किं कथनीयम्? एष हि यणादिष्टार्थम आरम्भः। अर्थात यणादिष्टार्थम अत्र एतस्य सूत्रस्य आरम्भः वर्तते। एतदपि तदा उच्यते एतदपि सूत्रमं वर्तते अयणादिष्टार्थमेव। यदा यणादेशः न भवति तदा एतस्य प्रवृत्तिर्जायते। कदा च यणादेशः न भवति तदा उच्यते शाकलं, यत्र शाकलस्य लोपः शाकलस्य इत्यादि सूत्राणां यत्र प्रवृत्तिर्जायते तद्विषये उच्यते। तदा कथितं पूर्वं स्मारयति उक्तं वा किमुक्तं समासशाकलं न भवति यथा तर्ह्यञ्च तरकारो लुप्यते, अंचतेः अकारः लुप्यते। अंचतेः अकारः यदा यत्र लोपः भवति, यथा दधीचः वधु अधीच इत्यत्र तु यण न भवति। चोस्तरः तत्र बाधकः भविष्यति, अर्थात् चोः इति सूत्रेण तत्र प्रवृत्तिः स्यात्। चोः इति सूत्रस्य कः अर्थः, यस्य प्रवृत्तिरत्र साध्यते तद्विषये वयं वदामः। चोः इति सूत्रं यदस्ति तत् कथयति यत् अत्र एवं लुप्ताकारेंच तौ परे पूर्वस्य अंतोदात्तः स्यात्। एतत् सूत्रस्य तात्पर्यं वर्तते। लुप्त अकारे अंचतो यस्य अंच धातोः अकारस्य लोपः वर्तते तादृशे अंचतौ परे पूर्वस्य अन्तः उदात्तः भवति इति। एवं तत्र चौः स्वरस्य कथनं वर्तते। सूत्रमस्ति चौ इति, तेन अत्र कार्यं जायते। चौ इति सूत्रेण तादृशं तस्य विषये अत्र एतत् चिन्तयति। तेन अधीचः मधुचः इत्यत्र अकारस्य लोपः सत्त्वात् चौ इति सूत्रेण अत्र अधिघटकः ईकारः सः उदात्तः भवति। अधीचः अधीच इति चुस्वरः तत्र बाधकः भविष्यति तात्पर्यम्। अर्थात एतस्य अनिगन्तोञ्चतौ व प्रत्यय सूत्रस्य प्रवृत्तिर्न भवति। अयमेव इष्यते, किन्तु अयम् इष्यते। अर्थात तत्रापि अनिगन्त यत्र अनिगन्तत्वं वर्तते तत्र एतस्य प्रवृत्तिर्भवति। अयमेव इष्यते। वक्ष्यति एतत् चोः अनिगन्तचेतो वा प्रत्यय इति। तो अत्र यत्तर्हि नेरेव प्रकृतिस्वरं शास्त्रे, नेरेव अर्थात नी घटकस्य इकारस्यैव अत्र प्रकृतिस्वरं शास्त्री, अन्यस्य न भवति। अत्र एष हि यणादिष्टार्थः आरम्भः।
यत्र यण भवति तस्यापि यत्र ग्रहणं स्यात् एतदर्थम् अस्य आरम्भः वर्तते। एतदपि अयणादिष्टार्थमेव, अर्थात यत्र अयणादेशः नास्ति तत्र अयं चौ इति सूत्रं प्रवर्तते। कथम्? अकृते यणादेशे पूर्वप्रतिस्वरत्वे कृते उदात्त स्वरितो ऋण स्वरितो अनुदात्त से इत्येश्वरः सिद्धः भवति यथा न्यङ् इत्यत्र एवं उच्यते। तस्मात् अत्र उच्यते सुष्ठु उच्यते अनिगंत प्रकृति स्वरत्वे यणादेशे प्रकृति स्वर भाव प्रसंगः इति अनेन तत्र समाहितं यत अनिगंत प्रकृति स्वरत्वे यणादेशे प्रकृति स्वर भाव प्रसंगः प्रकृति स्वरस्य प्राप्ति स्यात्। यतो हि नेह यदा यणादेशे कृते अनचकत्वात् अत्र कस्य स्वरः भवति इति प्रश्नः कश्चन कर्तुं शक्नोति। तदा उच्यते यत्र यण् भविष्यते तस्मिन् विषये अंतरंगमपि यणं बाधित्वा पूर्वं नेह स्वरः भवति एवं प्रत्यंगादिषु अनिगन्तः इति प्रतिषेधः भविष्यति। पश्चात् यणादेशः अनन्तरम् अत्र उदात्त स्वरितो ऋण स्वरितो अनुदात्त इति सूत्रेण स्वर व्यवस्था अत्र जायते। एवं तात्पर्यम् एतस्य समाहितं भगवता भाष्यकारेण। अतः अत्र यत् भाष्यस्य कथनं वर्तते तस्मात् सुष्ठु उच्यते अनिगन्त प्रकृति स्वरत्वे यणादेशे प्रकृति स्वर भाव प्रसंगः प्रकृति स्वरस्य अत्र प्रसंगः भवितुमर्हति। एवं अत्र उपपादितम्। यतो यणादेशस्य स्थान भावः अत्र न भवितुमर्हति पूर्वकृति स्वर विधानात् अपूर्व विधित्वं तस्य जायते इत्यपि प्रतिपादितं कैयटेन एतद्विषये। अग्रे तावत् पुनः एकः वार्तिक विशेषः वर्तते चोरनिगन्तोञ्चतावप्रत्यये इति वार्तिकम्। चुस्वरात् अनिगन्तः अञ्चतौवप्रत्यय इत्येतद् भवति विप्रतिषेधे। अर्थात यत्र चु स्वर चौ इति सूत्रेण स्वरस्य प्राप्तिः वर्तते एवं अनिगोन्त चितौ वप्रत्यय इति सूत्रेणापि तत्र स्वरस्य प्राप्तिः वर्तते। उभयोः प्राप्तयोः अत्र परत्वात् अत्र अनिगन्तोञ्चतौ वप्रत्यय इति सूत्रेण स्वरव्यवस्था जायते। यथा चु स्वरस्य अवकाशः वर्तते दधीचः दधीचा दधीचे इत्यत्र अनिगेन्तेञ्चता वप्रत्यय इत्यस्य अवकाशः पराङ् पराञ्चौ पराञ्चः इति भवति। इह उभयोः प्राप्तिर्भवति अवाचा अवाचे इत्यत्र। अत्र अनिगञ्जतो अप्रत्यय इत्येतत् भवति विप्रतिषेधः अर्थात् परत्वात् प्रबाधे एतत् सूत्रं प्रवर्तते। अग्रे तावत् पुनः एकं वार्तिकं भवति नवाचुस्वरस्य पूर्वप्रतिस्वर भाविनि प्रतिषेधादितरथा हि सर्वापवादः इति वार्तिकम्। किं वक्ति एतत् विषये वार्तिककारः तत् सर्वम् अत्र विचारयति भाष्यकारः एतद् वार्तिक विषये। न वा एतद् विप्रतिषेधापि सिद्ध्यति अर्थात् परत्वादपि अत्र अवाचा अवाचे इत्यस्मिन् स्थले अनिगन्तोञ्चतावप्रत्यये इति सूत्रेण परत्वाद् व्यवस्था स्वरव्यवस्था न भवितुमर्हति। न वा एतद् विप्रतिषेधेनापि सिद्ध्यति। कथं तर्हि सिद्ध्यति? चुस्वरस्य पूर्वपद प्रकृति स्वर भाविनी प्रतिषेध अर्थात चुस्वरस्य पूर्वपद प्रकृति स्वर यत्र भावी भवति तत्र एतत् सूत्रं न प्रवर्तते इति ज्ञापनीयं स्यात्। चुस्वरः पूर्वपद प्रकृति स्वर भाविनः प्रतिषेध्यः अर्थात तत्र तस्य प्रवृत्तिर्नैव जायते। इतरथा हि सर्वापवादः चुस्वरः अन्यत्र तु चुस्वरः सर्वस्य अपवादः भवितुमर्हति किन्तु यत्र पूर्वप्रकृतिस्वर भावित्वं वर्तते तत्र एतस्य प्रवृत्तिर्नैव जायते एवं ज्ञाप्यते तत्र। तेन अक्रियमाणे हि प्रतिषेधे सर्वापवादोऽयं चुस्वरः यत्र प्रतिषेध अक्रियमाणे हि प्रतिषेधे यत्र प्रतिषेधः नास्ति तत्र सर्वापवादः चुस्वरः भवति। कथं? प्रत्ययस्वरस्य अपवादः अनुदात्तौ सुप्पितौ इति प्रत्ययस्वरस्य अपवादः भवति। प्रत्ययः इति सूत्रेण सर्वे प्रत्ययाः अनुदात्ताः भवन्ति किन्तु अनुदात्तौ सुप्पितौ अपवादात् प्रबाध्य कथयति यः प्रत्ययः सुप्रत्ययः यश्च पित प्रत्ययः न तु एवं भूताः प्रत्ययाः अनुदात्ताः भवन्ति न तु उदात्ताः भवन्ति। अनुदात्तौ सुपितौ इत्यस्य
उदात्त निवृत्ति स्वरः तत्र उदात्त निवृत्ति स्वरस्य चुस्वरः भवति स यथैव उदात्त निवृत्ति स्वरं बाधते एवं अनिगन्त स्वरमपि बाधेत यदि तावत् संख्यातः साम्यम् अयमपि चतुर्थः समासान्तो दात्वस्य अपवादः कः भवति अव्ययस्वरः अपवादः भवति अव्ययस्वरस्य कृतस्वरः अपवादः भवति कृतस्वरस्य च अयम् अपवादः भवति अर्थात् अनिगन्त प्रत्यय सूत्रेण विहितः स्वरः सः अपवादः भवति तो उभयोः चतुर्थयोर्युक्तः विप्रतिषेधः उभयोः चतुर्थः युक्तः विप्रतिषेधः तो सतिशिष्टः तर्हि चुस्वरः तर्हि सतिशिष्टः चुस्वरः तस्य प्रवृत्तिः स्यात् कथं चौ इत्युच्यते यत्र अस्यैतद् रूपं भवति यत्र अस्य तत्र यत्रास्य एत रूपं भवति ऐ तत्र ए इति रूपं भवति तद् विषये उच्यते चौ इत्युच्यते यत्र अस्यैतद् रूपं भवति प्रश्नः भवति यत् क्व चास्य एतद् रूपं भवति एतद् रूपं यद् भवति भवता उक्तं तत्र कुत्र भवति एतद् रूपम् अत्र प्रश्नः जायते तदा उच्यते यत् यजादौ असर्वनामस्थाने विनिर्वृत्ते अकार लोपे नकार लोपे चक्रते यकारादौ अजादौ प्रत्यय परे सर्वनाम स्थान भिन्ने प्रत्यय परे तस्य अविनिर्वृत्ते अकार लोपे नकार लोपे चक्रते यत्र अंच इत्यत्र नकारस्यापि लोपः जातः अकारस्यापि लोपः जातः एवं भूते तथा सति तत्र तस्य ग्रहणं तस्मात् सुष्ठु उच्यते नवा च्युत स्वरस्य पूर्वपद प्रकृति स्वर भाविनी प्रतिषेधात् इत्यर्था ही सर्वापादा अर्थात पूर्वपद स्वर भाविनी प्रतिषेधात् ये अन्य स्वराः अत्र प्राप्तः भवन्ति तेषां सर्वेषाम् अयम् अपवादः भवति च्युत स्वरः किन्तु पूर्वपद स्वरस्य अपवादः न भवितुमर्हति इति तात्पर्यम् आयाति सर्वापवादः च्युत स्वरस्य निवर्तयति अत्र लक्षणगणनायां द्वयोरपि चतुर्थत्वम् एव सिद्ध्यति एवं अव्ययस्वर इत्यस्य तात्पर्यं भवति तो तत्पुरुषे तुल्यार्थ इति सूत्रेण यः प्रकृतिस्वरः भवति स एव अत्र अव्ययस्वरत्वेन गृह्यते सतिशिष्टः तथा सर्वावयवः चुस्वरः अत्र भवति केवलम् अनिगन्तोच्यताव प्रत्यय इति सूत्रं विहाय एवं अत्र भूयान् अत्र विचारः प्रस्तौति भाष्यकारः अग्रे तावत् वार्तिकं भवति विभक्तिषत् स्वरात् कृत् स्वरः विभक्तिस्वरात् ईषत् स्वराच्च कृत् स्वरः भवति विप्रसेदः यत् विभक्ति स्वरस्य प्राप्तिर्भवति यथा अनुदात्तो सुप्रीतो इति विभक्ति स्वरस्य प्राप्तिः एवं ईषत् स्वराच्च ईषत् स्वरस्य यथा ईषत् काडारः ईषत् पिङ्गलः इत्यत्र यः स्वरस्य यत् स्वरस्य विधानं वर्तते एवं कृत स्वरः तो विभक्ति स्वरात् ईषत् स्वराच्च कृत स्वरः अत्र बलवान् भवति तस्य बलवत्ता अत्र परत्वादेव अत्र उच्यते विभक्ति स्वरस्य अवकाशः अक्षसौण्डः स्त्रीसौण्डः अक्षयसौण्डः अक्षसौण्डः स्त्रीसौण्डः अत्र विभक्तिस्वरः एवमेव कृतस्वरस्य अवकाशः भवति इद्मस्पूर्वश्चनः पलाश शातनः अत्र पूर्वाह्णे स्फोटकः अपराह्णे स्फोटकः इत्यत्र उभयोः प्राप्तिः वर्तते तस्य अत्र प्रसङ्गः स्यात् तदा अस्याम् अवस्थायाम् अत्र कथयति भाष्यकारः कृतस्वरः भवति विप्रतिषेधः अत्र विप्रतिषेधेन कृतस्वरस्य विधानं भवति तेन ईषत् अत्र
स्वरस्य अवकाशः ईषत् कडारः ईषत् पिंगलः इत्यत्र एतत्सूत्रस्य प्रतीयते जायते। कृतस्वरस्य स एव कृतस्वरस्य तत्र उदाहरणत्वं यः पूर्वं दत्तः स एव वर्तते। अत्र स एव इत्यर्थः अर्थात् इदमः प्रवचनः पलाशशातनः एते उदाहरणविशेषाः तस्य वर्तन्ते कृतस्वरस्य। ईषत्स्वरस्य अत्र उच्यते ईषत् काडारः ईषत् पिंगलः युभयं प्राप्नोति क्लीशत् भेदः कृतस्वरः भवति विप्रसेदः अत्रापि स्वरस्य एवं चित्स्वरात् धारिस्वरः चित्स्वरात् धारिस्वरो भवति विप्रसेदेन चित्स्वरात् हारिस्वर इत्यस्य तात्पर्यं भवति। चित्स्वरस्य अवकाशः कः भवति चलनः चोपनः अत्र चलनः अत्र युच् प्रत्ययः युचित्यर्थ चित्स्वरस्य अवकाशः तन्तुदात्तः भवति। हारिस्वरस्य अवकाशः यागिकाश्वः वैयाकरणः अस्ति इत्यत्र हारिस्वरस्य अवकाशः भवति। इह उभयं प्राप्नोति पितृगवः मातृगवः हारिस्वरो विभवति अत्र विप्रतिषेधे। एवं कृतस्वरात् हारिस्वरः विप्रतिषेधेन भवति। कृतस्वरस्य अवकाशः इदमः प्रवचनः पलाशातनः हारिस्वरस्य स एव अर्थात् पितृगवः मातृगवः इति। इह उभयं प्राप्नोति अक्षहृतः शा वाडवाहरः हारिस्वरो भवति प्रतिषेधेन। अग्रे तावदुच्यते नवाहरण प्रतिषेधो ज्ञापकः कृतस्वराबाधकत्वस्य कृतस्वराबाधकत्वस्य हरण प्रतिषेधः ज्ञापकः न भवति। जय श्री राम। अर्थात् नवा अर्थः विप्रसेद अर्थ विप्रतिषेधं मत्वा अत्रैव भूतः विचारः यः कृतः वर्तते स उचितः नास्ति तर्कसङ्गतः नास्ति। किं कारणं हरण प्रतिषेधो ज्ञापकः हरण प्रतिषेधः अत्र ज्ञापकः भवति। कथं भवति ज्ञापकः कस्य हरण स्वरः अत्र ज्ञापकः भवति कृतस्वराबाधकत्वस्य नवा अर्थः विप्रतिषेधेन किं कारणं हरण प्रतिषेधः ज्ञापकः कृतस्वराबाधकत्वस्य यदा अहरणे इति प्रतिषेधं शास्ति तज्ज्ञाप्यति आचार्यः न कृतस्वरः हारिस्वरं बाधते। एवं तात्पर्यम् एतस्य जायते। अधुना वयं तत्र एतद् ग्रन्थं पश्यामः एतद्विषये। यतोहि अत्र स्वर विषये विशेषतः समासस्वर विषये भूयान् विचारः समागतः अत्र अष्टाध्यायी ग्रन्थे। तत्र कस्मिन् समासे केन सूत्रेण स्वरव्यवस्था स्यात् केन सूत्रेण वा न स्यात् यद्यपि सामान्य तत्पुरुष विषये केवलं तत्र समासान्तो दात्तता एव सिद्ध्यति किन्तु विशिष्ट भूमौ पूर्वप्रकृतिस्वर विधानमपि जायते यस्य विषये पूर्वम् उक्तमासीत्। अधुना तावत् यानि सूत्राणि यत्र निर्दिष्टानि सन्ति तानि तु तत्र तेन रूपेण स्वकार विषये तेषां प्रवृत्तिर्जायते एव किन्तु अत्र पूर्वप्रकृतिस्वर विषये एतद् विधानं वर्तते यत्र यत्र तत्पुरुष समासः तत्रापि पूर्वपद प्रकृतिस्वरस्य विधानं जायते एव। तद्विषये प्रथमं सूत्रं वर्तते तत्पुरुषे तुल्यार्थ तृतीया सप्तम विमानाभ्यय द्वितीया कृत्याः इति सूत्रं वर्तते। तत्सूत्रम् एतद्विषये पूर्वपद प्रकृति स्वरस्य विधानं करोति एतस्मिन् स्थले किन्तु तत्रापि काचन विसंगतिः अत्र दृष्टा वर्तते। अतएव तत्र पृथक् पृथक्तया समेषां सूत्राणां व्याख्यानम् अपेक्षितम् आसीत्। समास विषये तस्यैव स्वरूपम् अत्र प्रदर्श्यते शास्त्रकारेण।
तद्विषये अत्र एतत्सूत्रं तादौ अनिगन्तोञ्च तौ प्रत्यय इति सूत्रस्य विषये अत्र विचारः वर्तते। तदरीत्या अत्र उच्यते यत् चित्स्वरस्य अवकाशः चलनः चोपन यथा अस्माभिः उक्तं युच् प्रत्ययः, हारिस्वरस्य अवकाशः अत्र याज्ञिकाश्वः वैयाकरणः अस्ति इत्यरूपेण अत्र वर्तते। अत्र हारिस्वरस्य तत्र विधायकं किं सूत्रं वर्तते, तत्र सप्तमी हारिणौ धर्मे अहरणे सप्तम्यन्तं हारिवाचि च आद्युदात्तं धर्मे परे एवं रूपेण अत्र सूत्रम् अस्ति। देयं च स्वीकरोतीति स हारि इत्युच्यते। धर्म्यम् इत्याचार नियतं देवं देयं भ्रकुटे कार्षापणम हले द्विपदिका एवं रूपेण एते उदाहरण विशेषाः प्रयोगाः अत्र दत्ताः सन्ति। तस्य ये विषये अत्र चिन्ता अत्र कृता। इह अतएव उच्यते कृत्स्वरात् हारिस्वरो भवति विप्रतिषेधेन कृत्स्वरस्य अवकाशः इदमप्रवचनः पलाशागमः। अत्र हारिस्वरस्य सएव उदाहरणं वर्तते पितृगेव तत्र याज्ञिकाश्वः विनाशः अयि उभयं प्राप्नोति अर्थात् अक्षरतबाडवाहारः इत्यस्य किं तात्पर्यं भवति तदा उच्यते हारिस्वरो भवति। हारिस्वरः अत्र विप्रतिषेधेन अर्थात् परत्वात् भवति इत्यर्थः। अग्रे तावत् उच्यते नवाहरण प्रतिषेधो ज्ञापकः। अहरणे यल्लिखितं वर्तते सम्मा सप्तमी हारणो धर्मे अहरणे। तो अहरणे यत् प्रतिषेधः अहरण इति रूपेण हरण प्रतिषेधः यः भवति तत् ज्ञापयति यत् तत्र उच्यते नवाहरण प्रतिषेधो ज्ञापकः कृत्स्वरा बाधकत्वस्य। कृत्स्वरा बाधकस्य तो हरण प्रतिषेधः अत्र ज्ञापकः न भवति। नवार्थः विप्रतिषेधः किं कारणं हरण प्रतिषेधो ज्ञापकः कृत्स्वरा बाधकत्वस्य यदयम् अहरणे इति प्रतिषेधं शास्ति तद् ज्ञापयति तद् ज्ञापयत्याचार्यः। सः कथयति अत्र कृतस्वराबाधकत्वस्य ज्ञापकः भवति। कृतस्वरस्य अबाधकत्वं जायते यदम् अहरणे प्रतिषेधः तद् ज्ञापयति आचार्यः न कृतस्वरः हारिस्वरं बाधते इत्यं ज्ञापयति। अग्रे तावत् भाष्यकारः विचारं कथयति भवान् यत् अत्र कृतस्वरः हारिस्वरं बाधते इति ज्ञापयति तद्विषये अत्र प्रतिपादयति यत् नवा अर्थः विप्रतिषेधे अर्थात् तत्र विप्रतिषेधविधानम् उचितं नास्ति। किं कारणं हरणप्रतिषेधः बाधकः कृतस्वराबाधकत्वस्य कृतस्वराबाधकत्वस्य हरणप्रतिषेधः ज्ञापकः भवति। हरणप्रतिषेधः यद् ज्ञापयति तस्य स्वरूपं किं जायते यदा अहरणे इति प्रतिषेधं शास्ति तदा ज्ञापयति। यदा न कृतस्वरः हारिस्वरं बाधते कृतस्वरः हारिस्वरं नैव बाधते उच्यते नै तदस्ति व्यापकम्। तो अत्र अनोभावकर्म च इत्येतस्मिन् प्राप्ते ततः एतत् उच्यते। यतोहि अनोभावकर्म वचनः इति यत् सूत्रं वर्तते तत् सूत्रम् अत्र कथयति कारकात् परमन प्रत्ययान्तं भाववचनं कर्मवचनं च दोदात्तम्। एवं तदा अत्र
एतद्विषये पुनः अत्र भाष्यकारः कथयति अनोकर्मभाववचनः इत्येतस्मिन् प्राप्ते तत एतदुच्यते यद्येवं साधीयः ज्ञापकम् कृतस्वरस्य अपवादः अनोकर्मवचनः अनोभावकर्मवचनः इत्यस्य ज्ञापकः भवति बाधकं किल अयं बाधते अत्र बाधकं यद् वर्तते तत् अयं बाधते किं पुरस्तन्न बाधिष्यते अर्थात् एवं भूतं किमर्थं यस्य बाधनम् एतन्न कुर्यात् तदा उच्यते युक्तस्वरश्च कृतस्वरात् भवति विप्रच्छेदः युक्तस्वर इत्यस्य किं तात्पर्यम् अत्र युक्तस्वर इत्युक्तमस्ति यत् युक्तस्वरश्च कृतस्वरात् भवति विप्रतिषेधेन इति वार्तिकं लिखितं वर्तते तद्विषये अत्र उच्यते यत्र उक्तस्वरः भवति विप्रतिषेधेन युक्तस्वरः इत्यत्र एतद्विषये अत्र उच्यते यत् युक्तस्वरः यः भवति युक्तस्वरश्च स्वरात् भवति विप्रतिषेधेन युक्तस्वरस्य अवकाशः गो वल्लभः अश्ववल्लभः कृतस्वरस्य स एव गोसंख्या पशुसंख्या अश्वसंख्या अत्र तो उभयोः प्राप्तिर्भवति युक्तस्वरः भवति विप्रतिषेधेन अत्र युक्तस्वरः विप्रतिषेधेन भवति अत्र युक्तस्वरस्य व्यवस्था विषये किञ्चित् अत्र चिन्तते किं सूत्रं येन एतत् कार्यं जायते तद्विषये अत्र भाष्यकारः कथयति यत् युक्तवाचिनि समासे पूर्वम् आद्युदात्तं स्यात् इति सूत्रस्य तात्पर्यं वर्तते युक्ते च येन अत्र युक्तस्वरस्य विषये अत्र उच्यते युक्तस्वरस्य अवकाशः गोवल्लभः अश्ववल्लभः कृतस्वरस्य स एव यह गोसंख्या पशुसंख्या अश्वसंख्या अत्र उभयोः प्राप्तिर्भवति किन्तु युक्तस्वरार्थात् युक्ते च इति सूत्रेण अत्र पूर्वपदस्य आद्युदात्तत्वविधानम् एव भवति विप्रतिषेधेन अर्थात् परत्वात् प्रवाक्ये एवं शोभनः विचारः अत्र समागतः वर्तते भाष्ये एतस्मिन् सूत्रे अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।